संस्कृतसाप्ताहिक्याः अस्मिन् संस्करणे भवतां संस्कृतानुरागिणां स्वागतं विदधाति कार्यक्रमप्रस्तोत्री इयं साधना शर्मा। वृष्टिबिन्दुदशां वर्णयति सुभाषिते अस्माकं सहयोगी पुनीत त्रिपाठी। सन्तप्तायसि संस्थितस्य पयसो नामापि न ज्ञायते ताकारतया तदेव नलिनी पत्रस्थितिं राजते स्वात्यां सागरशोक्तिमध्यपतितम् सन्मौक्तिकं जायते प्रायेणोत्तममध्यमाधमदशा संसर्गतो जायते। नूनं शुक्तिसदृशानां संस्कृतानुरागिणां श्रेष्ठ श्रोतॄणां कर्णविवरं गत्वा कार्यक्रमः मुक्तकः भवति। अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः प्रस्तौति भगवत्स्तुतिम्। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम् प्रातर्नमामि महिषा सुरचण्डमुण्डा शुम्भासुरप्रमुखदैत्यविनाशदक्षाम् ब्रह्मेन्द्ररुद्रमुनिमोहनशीललीलाम् चण्डीं समस्तसुरमूर्तिमनेकरूपाम्। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति जगतः वार्ताः स्वीकृत्य प्रस्तौति सहयोगिनी निधि तिवारी। प्रधानमन्त्री नरेन्द्र मोदी विगते सोमवासरे 170,000-संख्यकेभ्यः नवनियुक्तेभ्यः कर्मिभ्यः नियुक्तिपत्राणि प्रदत्तवान्। केन्द्रप्रशासनेन ग्राम्य विकासाय उत्तरप्रदेशान्ध्रप्रदेशयोः कृते 15 वित्तायोगस्य अन्तर्गतं 2,000 कोटि रूप्यकाणां अनुदानम् अनावृत्तम्। प्रधानमन्त्री नरेन्द्र मोदी मध्यप्रदेशस्य खजुराहोस्थले केनबेतवा राष्ट्रिय नदी संयोजन परियोजनायाः शिलान्यासं स्थापितवान्। राष्ट्रेण पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य 100तमी जयन्ती आमानिता। राष्ट्रपति पदासीनया द्रौपदी मुर्मू इत्यनया वीरबाल दिवसावसरे उत्कृष्टोपलब्धिलब्धेभ्यः 17 बालेभ्यः प्रधानमन्त्री राष्ट्रिय बाल पुरस्काराः प्रदत्ताः। प्रधानमन्त्रिणा वीर बाल दिवसावसरे सुपोषित ग्राम पञ्चायताभियानं शुभारम्भितम्। पञ्चमाष्टम कक्षयोः वार्षिक परीक्षायाम् असफल छात्राणां परवर्ति कक्षां प्रति प्रोन्नति परानीतिः केन्द्रप्रशासनेन निरस्तीकृता। प्रसिद्धः चलच्चित्र निदेशकः श्याम बेनेगलः मुम्बय्यां दिवङ्गतः। धन्यवादाः।
अद्य अस्माभिः सह संवादाय उपस्थिताः सन्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य शैक्षणिक विभागस्य अधिष्ठातारः प्रोफेसर मदन मोहन झा वर्याः। संवादं च साधयति निधि झा। अभिवादये प्रियाः मे सखायः। अद्यास्माकं सन्निधौ विद्यन्ते आचार्याः प्रोफेसर मदन मोहन झाः महाभागाः। इमे आचार्याः केन्द्रीय संस्कृत विश्वविद्यालये शैक्षणिकाध्यक्षत्वेन अथ शैक्षणिक कल्याणाध्यक्षत्वेन सुरभारतीं सेवमानाः विविद्यन्ते। भवताम् आकाशवाण्यां प्रणति पुरस्सरं स्वागतम् अभिनन्दनं च व्याचष्टे। नमो नमः। महोदयः, संस्कृत भाषायाः पठन पाठने भवद्भिः बहुधा विविध नवाचाराः प्रविधयः सृष्टाः उपयुक्ताः च वर्तन्ते। पारम्परिक विधिः अथ च नवाचार्योः मध्ये को भेदः? आम्, प्रश्नः समुचितः वर्तते। पारम्परिक शास्त्राणाम् अध्ययने अध्यापने पारम्परिक विधीनां प्रयोगः तु भवति एव। सहैव यदि प्राविधिक विधीनां नवाचाराणां यदि तत्र उपयोगः भवति तर्हि सः विषयः सरलः भवति। विषयस्य सरलीकरणम् आवश्यकं भवति, यतोहि छात्राः सम्प्रति मनोवैज्ञानिके अस्मिन् युगे सुगमतया शास्त्रस्य ज्ञानं प्राप्तुं ते प्रभवन्ति। तो सहजतया सरलतया विषयाणां ज्ञानार्थम् अवबोधनार्थं विविध तन्त्रांशानाम् उपयोगं तु अपेक्षितमेव। एतदर्थमेव तत्र पश्यन्तु, यथा कक्षायां भवति सिद्धान्त व्याकरण सिद्धान्त कौमुदी पठन्ति जनाः, तत्र धाराद्वयं वर्तते, नवव्याकरणं प्राचीनव्याकरणम्। उभयोः ये टीकाग्रन्थाः सन्ति पृथक् पृथक् भवन्ति, परम् अस्माकम् एकस्मिन्नेव तन्त्रांशे उभयोः सम्मेलनम् अस्ति। अर्थात् अष्टाध्यायी सिद्धान्तकौमुदी इति ऐप् वर्तते, तन्त्रांशः वर्तते। तत्र प्राचीनव्याकरणे ये टीकाग्रन्थाः सन्ति तेषामपि समन्वयः भवति, अपि च नव्यव्याकरणे ये टीकाः सन्ति तेषामपि समन्वयः अस्ति। अर्थात् एकत्रैव सर्वेषाम् उपलब्धिः वर्तते। अथैव कक्षायां यदा कश्चन शब्दः समागतः, तत्र यदि इयं शङ्का जायते यत् अस्य शब्दस्य कः अर्थः, साक्षात् शब्दकल्पद्रुम वाचस्पत्यम् इत्यस्य उद्घाटनं तु तत्र कक्षायां न भवितुमर्हति, परन्तु मोबाइल यंत्र मध्ये यदि शब्दकल्पद्रुमः वर्तते, वाचस्पत्यं वर्तते, तत्सहसैव उद्घाट्य शङ्का निवारणं भवितुमर्हति। एवं प्रकारेण विविध विषयाणां संधि समासादि विषयाणां यदि नवाचार माध्यमेन उपस्थापनं कक्षायां भवति तर्हि छात्राणां कृते सुकराय भवति। व्याकरणशास्त्र दुरूह शास्त्रम् इति न भवति। एतदर्थं प्रायः वयं तु कुर्मः कक्षासु नवाचारस्य प्रयोगः। सत्यं, बहु समीचीनं। महोदयः, सर्वदा लोके श्रूयते यत् संस्कृतम् अधीत्य छात्राः निरुद्योगिनः भवन्ति। अस्यां दिशि भवद्भिः के च वृत्त्यवसराः छात्रहिताय प्रकल्पिताः? इदं तु लोकभ्रान्तिः एव अस्ति मुख्यरूपेण। अस्माकं तु ये छात्राः भवन्ति ते 100% एम्प्लॉयमेंट अस्माकं संस्कृते अस्ति। न कोऽपि छात्रः अध्ययनं संस्कृतम् अध्ययनं कृत्वा निरुद्योगिनः भवन्ति, यतोहि न केवलम् आधुनिके समाजे ते स्ववृत्तिं प्राप्नुवन्ति, अपि तु यत्र प्रशासने अपि च विद्यालये मन्दिरे सेनायां सर्वत्र तेषां कृते अवसरः कल्पितः वर्तते। ते गच्छन्ति अपि। अस्माकं पश्यन्तु, ये गुरुकुलीयाः छात्राः अपि IAS IPS भवन्ति, तर्हि तेषां कृते तु मार्गम् उन्मुक्तं वर्तते एव। केवलं संस्कृतम् अधीत्य ते निरुद्योगिनः न भवन्ति, ते सर्वत्र किमपि किमपि कृत्वा स्वजीवनं यापनं तु कुर्वन्ति एव। अस्माकं संस्कृते ये छात्राः अध्ययनं कुर्वन्ति तेषां प्रतिशतं न्यूनः एव छात्राः निरुद्योगिनः भवन्ति। प्रायः सर्वेपि कुत्रचित् उद्योगं प्राप्नुवन्ति एव। अर्थात् 100% प्लेसमेंट अस्माकं संस्कृते अस्ति इति अहं मन्ये। बहु समीचीनम्। आचार्याः, सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयेन विनूत्नाः पाठ्यक्रमाः प्रारब्धाः। किमेते पाठ्यक्रमाः पूर्वमेव स्थापित आधुनिक विद्यालयैः सह स्पर्धितुम् अथवा उत्तम गुणोत्कर्षं प्रदातुं सक्षमाः? उत्तमः प्रश्नः अस्ति। अस्माकं केन्द्रीय संस्कृत विश्वविद्यालये
यदा अस्माकम् आचार्याः श्रीनिवास वर्खेडी महोदयाः कुलपतित्वेन समागताः कुलपतिरूपेण, ततः परं वयं पश्यामः यत् संस्कृत विश्वविद्यालये प्रायः नवाचाराणामेव प्रचलनं जायते, ततः आरभ्य एव। एवं रीत्या पश्यन्तु, अस्माकम् आयुर्वेदशास्त्रं वर्तते। आयुर्वेदशास्त्रं प्रथमम् अस्माकं संस्कृते एव आसीत्। संस्कृतस्यैव धरोहररूपेण आयुर्वेदशास्त्रमस्ति, परम् अस्माकमेव छात्राः तत्र प्रवेष्टुम् अर्हाः न भवन्ति, यतोहि तत्र नीट् द्वारा तस्य चयनं जायते इति विचिन्त्य एव अस्माकं कुलपतयः एवं चिन्तितवन्तः यत् अस्माकं यत् शास्त्रम् अस्ति अस्माकं पार्श्वे भवतु इति विचिन्त्य एव अस्माभिः सार्धसप्तवर्षीय BAMS अथवा एवं चिन्तयतु आयुर्वेद गुरुकुलं नाम्ना एकस्य पाठ्यक्रमस्य चिन्तनं कृतवन्तः अस्माकं कुलपतयः। अस्माकमेव दत्तम् इति भारम् अस्य केन्द्रीय संस्कृत विश्वविद्यालय माध्यमेन अस्य सञ्चालनं भवतु। एवं रीत्या अस्माकं ये छात्राः पूर्वमध्यमा उत्तीर्णाः छात्राः अथवा 10वीं कक्षायाः कक्षाम् उत्तीर्य छात्राः साक्षात् प्रवेष्टुं शक्नुवन्ति प्रवेशपरीक्षा माध्यमेन। ततः परम् इंटीग्रेटेड आयुर्वेद BAMS कोर्स भवितुमर्हति, अर्थात प्राक्शास्त्री इंटरमीडिएट, ततः परं BAMS 5 वर्षीय आहत्य सार्धसप्तवर्षे तेषाम् उपाधिपूर्णं भवितुमर्हति। एवमेव धर्मशास्त्रमस्ति। अस्माकं भारतीय विधिशास्त्रं यदस्ति तत्तु मनुस्मृतिं विहाय कथं हिन्दू विवाह अधिनियम भवतु अथवा हिन्दू यत् लॉ अस्ति तस्य कल्पना कथं भवितुमर्हति, एतदर्थमेव यत् अस्माकं बार् कौन्सिल् माध्यमेन तत् स्वीकृतिं प्राप्य अस्माभिः LLB भारतीय विधिशास्त्रस्य एकं विभागम् उन्मुक्तवान् अस्माकम् एकस्मिन् परिसरे। अर्थात् अस्माकम् एवम् अस्माभिः वक्तुं शक्यते यत् वर्षद्वयात् परं कोर्ट् मध्ये संस्कृते तत्र बहस् भवितुमर्हति। संस्कृते अस्माकं वकीलः तत्र कार्यं करिष्यन्ति, अस्माकं जड्ज् ये भवन्ति, निर्णायकाः ये भवन्ति, ते संस्कृतमाध्यमेन निर्णयं लेखिष्यन्ति इति अस्माकं कल्पना अस्ति। एवमेव अस्माकं भारतीय प्रशासनिक सेवायां गन्तुम् एकस्य पाठ्यक्रमस्य उद्घाटनं जातम् अस्मिन् वर्षे। तत्र विधि यथा प्रशासनिक शास्त्रे यानि पत्राणि सन्ति इति आहत्य 5 विषयाणां समन्वयः अस्ति। 4 वर्षीय पाठ्यक्रमः वर्तते। 4 वर्षीय पाठ्यक्रमात् अनन्तरं यदि छात्राः प्रशासनिक सेवायां गच्छति अथवा न गच्छति चेत् तेषां कृते अवसरः भविष्यति यत् यस्मिन् कस्मिन्नपि 5 विषयेषु ते MA कर्तुं अर्हाः भवन्ति। अर्थात् तेषां मार्गं सर्वत्र भवति एव, न केवलं भारतीय प्रशासनिक सेवायाम् अन्येषु वृत्तिषु अपि ते गन्तुं सक्षमाः भवितुमर्हन्ति, यतोहि तेषां ज्ञानं तु तथैव वर्धितं भवति अस्मिन् पाठ्यक्रमे। साधु, धन्यवादाः। धन्यवादः महोदय। ज्ञानेन विज्ञानेन च परिपूर्णोऽयम् अंशः। संस्कृत सम्बद्धां सकलां वार्तां श्रावयति अस्माकं सहयोगी कृष्ण प्रसाद उपाध्यायः। लोकगायिकायाः स्वर्गीय शारदा सिन्हा वर्यायाः पुण्यस्मृतौ कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये कलारञ्जनी मंच इत्यनेन दिसम्बर मासस्य 20 दिनाङ्के एकः कार्यक्रमः आयोजितः। ऐषमो दिसम्बर 19 प्रसारभारती समवायस्य मुम्बाय्याः आकाशवाणी केन्द्रस्य आयोजकत्वे दिसम्बर 19 गुरुवासरे सर्वभाषा कविसम्मेलनम् अनुष्ठितम्। अस्मिन् भव्ये दिव्ये सभ्ये च कविसम्मेलने समवाप्त साहित्याकादेमी युवपुरस्कारः यो हि अस्मत् संस्कृत एकांशस्यापि भागत्वेन कार्यं करोति सः डॉक्टर युवराजः भट्टराई संस्कृत कवित्वेन आमन्त्रितो भूत्वा संस्कृत मातुः गुणगौरवं प्रास्तौत्। बालाद् अपि गृहीतव्यं युक्तम् उक्तं मनीषिभिः श्रावयति अस्माकं सहयोगी बालमनोवल्लरी प्रभागे जतिन शर्मा। अयि भो बालाः, अद्य वयं बुद्धिमान् शिष्यः
कथां शृण्मः। वाराणसी नगरे एकं गुरुकुलम् आसीत्। तत्रत्य गुरुः महापण्डितः आसीत्। विद्याभ्यासार्थम् एकदा कश्चन तरुणः गोपालकः आश्रमम् आगतवान्। आश्रमे गोपालकं दृष्ट्वा शिष्याः आश्चर्यचकिताः अभवन्। ते चिन्तितवन्तः यत् आश्रमे गोपालकः किं करोति। गोपालकः गुरोः समीपं गतवान्। सः उक्तवान्, आचार्य, अहं विद्याभ्यासार्थम् आगतवान्। सर्वे शिष्याः तत् श्रुत्वा गोपालकस्य परिहासं कृतवन्तः। परन्तु गुरुः गोपालकं प्रीत्या दृष्टवान्। सः गोपालकस्य बुद्धिपरीक्षार्थं पृष्टवान् यत् वत्स, देवः कुत्र अस्ति? तदा गोपालकः उक्तवान्, आचार्य, देवः कुत्र नास्ति। कृपया भवानेव समाधानं वदतु। सन्तुष्टः गुरुः उक्तवान्, देवः सर्वत्र अस्ति। देवः सर्वव्यापी। भवान् बुद्धिमान्, अतः अत्रैव वसतु इति गुरुः उक्तवान्। अनेन अवगम्यते यत् रूपेण गुणस्य निर्धारणं न करणीयम्। संस्कृत हिंदी मराठी भाषासु प्रस्तूयन्ते पञ्चवाक्यानि मुदिता वेतालेन। प्रथमं वाक्यमस्ति, अशोकस्तम्भः भारतस्य राष्ट्रीय चिह्नम् अस्ति। पहला वाक्य है, अशोक स्तंभ भारत का राष्ट्रीय चिन्ह है। मराठी में अशोक स्तंभ भारताचे राष्ट्रीय चिन्ह आहे। द्वितीयं वाक्यमस्ति, इदं चिह्नम् अशोकस्य सिंहस्तंभस्य अनुकृतिः वर्तते। दूसरा वाक्य है, यह चिन्ह अशोक के सिंह स्तंभ की अनुकृति है। मराठी में हे चिन्ह अशोकाच्या सिंह स्तंभाची अनुकृति आहे। तृतीयं वाक्यमस्ति, अशोकस्य सिंह स्तंभः सारनाथ स्थिते संग्रहालये सुरक्षितः अस्ति। तीसरा वाक्य है, अशोक स्तंभ सारनाथ स्थित संग्रहालय में सुरक्षित है। मराठी में अशोकाचा सिंहस्तंभ सारनाथ येथील संग्रहालयात सुरक्षित ठेवलेला आहे। चतुर्थं वाक्यमस्ति, मूलस्तंभस्य शीर्षे चत्वारः सिंहाः सन्ति। चौथा वाक्य है, मूल स्तंभ के शीर्ष पर 4 सिंह है। मराठी में मूल स्तंभाच्या शीर्ष भागावर 4 सिंह आहेत। पंचमं वाक्यमस्ति, मुण्डकोपनिषदः सत्यमेव जयते वाक्यम अपि अत्र लिखितम् अस्ति। पांचवा वाक्य है, मुण्डकोपनिषद का सत्यमेव जयते वाक्य भी यहाँ लिखा गया है। मराठी में मुण्डकोपनिषदचे सत्यमेव जयते हे वाक्य पण इथे लिहिलेले आहे। धन्यवादाः। तर्हि प्रविशामः आन्वीक्षिकी प्रभागे। डिसेम्बर् मासस्य 24तमे दिनाङ्के उपभोक्तृ संरक्षण अधिनियमः संसदि प्रस्तुतः। 25तमे दिनाङ्के मदन मोहन मालवीयस्य, गंगानाथ झा महोदयस्य, डॉक्टर मुख्तार अहमद अंसारी महोदयस्य, अटल बिहारी वाजपेयिनश्च जन्म अभवत्। 26तमे दिनाङ्के वीर बाल बलिदान दिवसः आमान्यते। 27 दिनाङ्के जन गण मन प्रथमं वारं गीतम्। 28 दिनाङ्के इण्डियन नेशनल कांग्रेस पार्टी इति दलस्य स्थापना जाता। अयि सुहृद् वर्याः प्रियाः श्रोतारः, भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् शुभकामनाश्च अस्मभ्यम् ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकम् ईमेल सङ्केतः वर्तते nsdsanskrit@gmail.com। आगामिनि सप्ताहे अस्मिन्नेव समये नूतनम् अङ्कम् आदाय पुनः उपस्थास्यामः। तावत्पर्यन्तं सर्वेभ्यः सादरम् अभिवादनम्। शुभं मङ्गलम्।